श्री नृसिंह अष्टोत्तर शतनाम स्तोत्रम् श्री नृसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेवो उपेन्द्रश्चाग्निलोचनः रौद्रशौरिमः वीरसुविक्रमपराक्रमः हरिकोलाहलश्चक्री विजयश्चाजव्ययः दैत्यान्तकः परब्रह्माप्यगोरो घोरविक्रमः ज्वालामुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्षसहस्राक्षो दुर्निरीक्ष्यः प्रतापनः महादंष्ट्रायुधः प्राज्ञो हिरण्यकनिषूदनः चंडकोपी सुरारिग्न सदार्थिग्न सदाशिवः गुणभद्रो महाभद्रो बलभद्र सुभद्रकः करालो विकरालश्च गदायु सर्वकर्तृकः भैरवाडंबरो दिव्यश्चागम्य सर्वशत्रुजित अमोघास्त्रशस्त्रधर सव्यजूट सुरेश्वरः सहस्रबाहुर्वज्रनख सर्वसिद्धर्जनार्दनः अनंतो भगवान् स्थूल सागम्यश्च परावरः सर्वमन्त्रैकरूपश्च सर्वयन्त्रविधारणः अव्ययः परमानन्दः कालजखगवाहनः भक्तादिवत्सलो व्यक्त सुव्यक्त सुलभशुचिः लोकैकनायकः सर्वशरणागतवत्सलः धीरोधरश्च सर्वज्ञो भीमो भीमपराक्रमः देवप्रियोऽनुजः पूज्यो भवहृत्परमेश्वरः श्रीवत्सवक्षः श्रीवास विभुसङ्कर्षणः प्रभुः त्रिविक्रमस्त्रिलोकात्मा कामः सर्वेश्वरेश्वरः विश्वम्भरस्थिराभश्च अच्युतः पुरुषोत्तमः अधोक्षजोक्षयः सेव्यो वनमाली प्रकम्बनः गुरुर्लोकगुरुस्रष्टा परञ्ज्योतिः परायणः ज्वालाहोबिलमालोल क्रोडाकारञ्जभार्गवाः योगानन्दश्च त्रवणः पावनो नवमूर्तयः।